ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ नवतितमोऽध्यायः। श्रीशुक उवाच सुखं स्वपुर्यां निवसन् द्वारकायां श्रियापतिः सर्वसम्पत्समृद्धायां जुष्टायां वृष्णिपुङ्गवै स्त्रीभिश्चोत्तमवेशाभिर्नवयौवनकान्तिभिः कन्दुकाभिर्हर्म्येषु क्रीडन्तीभिस्तडिद्युभिः नित्यं सङ्कुलमार्गायां मदच्युतभिरमतङ्गजैः स्वलङ्कृतैर्भटैरस्वैरथैश्चाकनकोज्ज्वलैः उद्यानोपवनाढ्यायां पुष्पितद्रुमराजिषु निर्विशदभृङ्गविहगैर्नादितानां समन्ततः रेमे षोडशसहस्रा पत्नीनामेकवल्लभः तावद्विचित्ररूपोऽसौ तद्गृहेषु महर्धिषु प्रोत्फुल्लोत्पल कह्लाराकुमुदां भोजरेणुभिः वासिताम्बलतो येषु कूजद्विजकुलेषु च विजहार विगाह्याम्भोहृदिनीषु महोदयः कुचकुङ्कुमलिप्ताङ्गः परिरब्धश्च योषिता उपगीयमानो गन्धर्वैर्मृदङ्गापणवानका वादयद्भिरमुदा वीणां सूतमागधबन्धिभिः शिच्यमानोऽच्युतस्ताभिर्हसन्तीभिः स्मशिरेचकैः प्रतिसिञ्चन विचिक्रीडे यक्षिभिर्यक्षराडिवा ताक्लिन्नवस्तविवितोरुकुचा प्रदेशा सिञ्चन्त्य उद्धृतव्रियकवर प्रसूना कान्तस्मरे चकजीरशयोपगुह्या जातस्मरो सबलसद्वदना विरेजुः कृष्णस्तु तस्तनविसज्जितकुङ्कुमास्रक्रीडा विसङ्गधुतकुन्तलवृन्दबन्धः सिञ्चनमुहुर्युवतिभिः प्रतिषेच्यमानो रेमे करेणुभिरिवेभपतिः परितः
नटानां नर्तकीनां च गीतवाद्योपजीविनां क्रीडालङ्कारवासांसि कृष्णोदात्तस्य च स्त्रियः कृष्णस्य एवं विहरतो गत्यालापेक्षितस्मितैः नरमाक्ष्वलिपरिस्वङ्गैः स्त्रीणां किलरिताद्धियः गोचरमुकुन्दैकधियो गिरौ नमत्तवज्जडा चिन्तयन्त्योरविन्दाक्षं तानि मे गदतः शृणु महिष्य ऊचुः कुररिबिलपसि त्वां वीतनिद्रा न शेषे स्वपिति जगति रात्र्यामीश्वरो गुप्तबोधा वयमिव सखि कच्चिद् गाढनिरभिन्नचेताल्नलिननयन हासोदारलीलेक्षितेन वयमिव सखि कच्चिद् गाढनिरभिन्नचेताल्नलिननयन हासोदारलीलेक्षितेन नेत्रे निमीलयसि नक्तमदृष्टबन्धुस्त्वमरोरवीषि करुणं बत चक्रवाकी निमीलयसि नक्तमदृष्टबन्धो त्वमरोरवीषि करुणं बत चक्रवाकी दास्यं गता वयमिवाच्युतपादजुष्टां किं वा स्रजं स्पृहयसि कवरेण बोढो दास्यं गता वयमिवाच्युतपादजुष्टां किं वा स्रजं स्पृहयसि कवरेण बोढो भो सदा निष्ठनसे उदनवल्लब्धा न लब्धनिद्रोऽधिगतः प्रजागरः सदा निष्ठनसे उदन्वन्नलब्धनिद्रोऽधिगतः प्रजागरः किं वा मुकुन्दापहृदात्मलाञ्छनः प्राप्तां दशां त्वं च गतो दुरत्यया मुकुन्दा प्रहृतात्मलाञ्छना प्राप्तां दशां त्वं च गतो दुरत्यया त्वं यक्ष्मणा बलवतासि गृहीत इन्दो क्षीणस्तमो न निजदीधिति भिक्षिणोऽसि यक्ष्मणा बलवतासि गृहीत इन्दो क्षीणस्तमो न निजदीधिति भिक्षिणोऽसि काचिन मुकुन्द गदितानि यथा वयं त्वं विस्मृत्य भो स्थगितगीरुपलक्ष्यसि नः मुकुन्द गदितानि यथा वयं त्वं विस्मृत्य भो स्थगितगिरुपलक्ष्यसे नः किं त्वाचरितमस्माभिर्मलया निलति प्रिया गोविन्दापाङ्गनिर्भिन्ने हृदि रयसि नः स्मरा मेघश्रीमस्त्वमसि दयितो यादवेन्द्रस्य नूना श्रीवत्साङ्कं वयमिव भवान् ध्यायति प्रेमबद्धः अच्युतकण्ठा सबलहृदयोऽस्मद्विधो वाष्पधारा स्मृत्वा स्मृत्वा वृषिजसि मुहुर्दुःखदस्तत प्रसङ्गः प्रियरावपदानि भाससे मृतसञ्जीविकया नया गिरा करवाणि किमद्य ते प्रियं वद मे वल्गितकण्ठकोकिला न चलसि न वदस्युदारबुद्धे क्षितिधर चिन्तयसे महान्तमर्था अपि बत वसुदेवनन्दनाङ्घ्रिं वयमिव कामयसे स्तनैर्विधर्तो
धर्तुं सुस्यध्रदाकर्षितावत सिन्धुपत्न्या सम्प्रत्यपास्तकमलश्रिय इष्टभर्तुः सुस्यध्रदाकर्षितावत सिन्धुपत्न्या सम्प्रत्यपास्तकमलश्रियम् इष्टभर्तुः यद्वद वयं मधुपदे प्रणयावलोकामप्राप्य मुष्टहृदया पुरुकर्षिता स्म यद्वद्वयं मधुपते प्रणयावलोकमप्राप्य मुष्टहृदया पुरुकर्षिता स्म हंसस्वागतमास्यतां पिबपयो ब्रूयङ्गशौरे कथा स्वागतमास्यतां पिबपयो भूयङ्गशौरे कथा दूतां त्वां नु विदाम कच्चिदजितः स्वस्यास्त उक्तं पुरा किं वा न चलसौहृदा स्मरति तं कस्मात् भजामो वयम् क्षोद्रालापय कामदं श्रियमृते सैवैकनिष्ठा स्त्रिया इति दृशेन भावेन कृष्णे योगेश्वरेश्वरे क्रियमाणेन माधव्यो लेभिरे परमां गते मात्रोऽपि यः स्त्रीणां प्रसह्याकर्षते मनः उरुगायोरुगीतो वा पश्यन्तीनां कुतः पुनः या सम्पर्यचरन् प्रेम्णा पादसंवाहनादिभिः जगद्गुरुं भर्ति बुद्ध्या तासां किं वर्ण्यते तपः एवं वेदोदितं धर्मामनुतिष्ठन् सतां गतिः इहं धर्मार्थकामानां मोश्चादर्शयत्पदा आदितस्या परं धर्मं कृष्णस्य गृहमेधिना आसन् षोडशसहस्रं महिषीयश्च शताधिका तासां श्रीरत्नभूतानामष्टौ या प्रागुदाहृता रुक्मिणी प्रमुखा राजन् ततपुत्राश्चानुपूर्वशः एकैकस्यां दश कृष्णो जी जनदात्मजा यावत्ते आत्मनो भार्या मोघा गतिरीश्वरः तेषामुद्दाम वीर्याणामष्टादश महारथा आसन्नुदारयशस्तेषां नामानि मे शृणु प्रद्युम्नश्चानिरुद्धश्च दीप्तिमान् भानुरेव च साम्बो मधुरबृहद्भानु चित्रभानुर्वृकोरुणः पुष्करो वेदबाहुश्च श्रुतदेवः सुनन्दनः चित्रबाहुरविरूपश्च कविर्न्यग्रोध एव च एतेषामपि राजेन्द्रा तनुजानां मधुद्विषः प्रद्युम्नासीद प्रथमा पितृवद रुक्मिणी सुतः सा रुक्मिणो दुहितरामुपये मे महारथः प्रथमासुतो
निरुद्धो भूनागायुधबलान्वितः तस्मात्सुतो निरुद्धो भूनागायुधबलान्वितः सा चापि रुक्मिणः पौत्रीं दोहित्रो जगृहे ततः वज्रदस्यावनयस्तो मौसलादवशेषितः प्रतिबाहुरभूत्तसमासु बाहुस्तस्य चात्मजः सुबाहो शान्तसेनो भोक्षतसेनस्तु तत्सुतः नाये तस्मिन् कुले जाता अधना अबहुप्रजाः अल्पायुषोऽल्पवीर्याश्च अब्रह्मण्याश्च जग्निरे यदुवंशप्रसूतानां पुंसां विख्यातकर्मणां संख्या न शक्यते कर्तुमपि वर्षायुतैर्नृपा तिस्रः कोट्यः सहस्राणामष्टाशीतिशतानि च आसन् यदुकुलाचार्या कुमाराणामिति श्रुता संख्यानं यादवानां कः करिष्यति महात्मनां यत्रायुता नामयुता लक्षेणास्ते स आहुकः देवासुरा हवहता दैतेया ये सुता सुदारुणा ते चोत्पन्ना मनुष्येषु प्रजादृप्ता बबाधिरे तन्निग्रहाय हरिणा प्रोक्ता देवा यदोकुले अवतीर्णा कुलशतां तेषामेकाधिकं नृपा तेषां प्रमाणं भगवान् प्रभुत्वेनाभवद्धरिः ये चानुवर्तिनस्तस्य बभ्युः सर्वयादवा शय्यासनाटनालापा क्रीडास्नानादिकर्मसु न विदुषन्तमात्मानं वृष्णयः कृष्णचेतसः तीर्थं चक्रे नृपूनां यदजन यदुषु स्वसरितपादशौचाम् विद्विष्टिग्धा स्वरूपां ययुरजितपरा श्रीर्यदर्थेऽन्ययत्नः यन्नामा मङ्गलग्नं सुतमथ गदितं यत् कृतो गोत्रधर्मः कृष्णस्य चित्रं क्षितिभरहरणं कालचक्रायुधस्य जयति जननि वासो देवती देवकी जन्मवादो यदुवर परसस्वै दोर्भिरस्यन्न धर्मा स्थिरचर ब्रजिनघ्नः सुस्मितश्रीमुखेन व्रजपुरवनिताना वर्धयन् कामदेवा इत्थं परस्य निजवर्तमरिरक्षयात्ता लीला तनुस्तदनुरूप विडम्बनानि कर्माणि कर्म कषाणानि यदोत्तमस्य श्रूयादमुस्य पदयोरनुवृत्तिमिच्छा
सत्यस्तयानुसवमेधितया मुकुन्दा श्रीमत्कथाश्रवणकीर्तनचिन्तयैति मध्यस्थयानुभवमेधितया मुकुन्दा श्रीमत्कथाश्रवणकीर्तनचिन्तयैति तद्धाम दुस्तरकृतान्तजवापवर्गं ग्रामाद्वनं क्षितिभुजोऽपि ययुर्यदर्था स्वस्ति श्रीमद्भागवते महापुराणे स्वस्ति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रीकृष्णचरितानुवर्णनं नाम नवतितमोऽध्यायः हरिः ओं तत्सत् कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। बोले भागवत भगवान की जय।